सुप्रभात मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च सरल संस्कृत संभाषण यूट्यूब दृश्य समृद्धि वार्ताः श्रूयन्ताम्। संस्कृत दिन समारोह लखनऊ केंद्रीय संस्कृत विश्वविद्यालयः PN3 केंद्रीय विश्वविद्यालयः इत्यनयोः सहकारे 16 दिनांके शुक्रवासरे संस्कृत दिन समारोह संपन्नः। उपप्राचार्य संगीता सक्सेना अध्यक्षं निरवहत्। विद्यार्थिभ्यः सुभाषित गान स्पर्धा आसीत्। किशोरी प्रखरः अरण्याच क्रमशः प्रथम द्वितीय तृतीय पुरस्कारान् कुमारी शांतवना कुमारी सृष्टि च समाधानकरं बहुमानं च प्राप्नुवन्। शनिवासरे द इंडियन पब्लिक इंटर कॉलेज मध्ये संस्कृत श्लोक गान स्पर्धा समजनी। प्रथम स्थानं साक्षी तिवारी, द्वितीय स्थानं मोहसिन खान व्याख्या सिंह, तृतीय स्थानं शंगमा रोशनी च प्राप्नुवन्। मुख्य वक्तृरूपेण प्राध्यापिका प्रधानाध्यापिका श्रीमती उषा उपेति हितवचनानि संस्कृत अध्ययन विषये अभाषत। शनिवासरे प्रकाश बाल विद्या मंदिरे संस्कृत श्लोक गान स्पर्धा आयोजिता। कुमार गौरव कुमार आर्य कुमार आयुष कुमारश्च क्रमशः प्रथम द्वितीय तृतीय स्थानं प्राप्नुवन्। कुमार कृष्ण समाधानकरं पुरस्कारं प्राप्नोत्। वक्तृरूपेण प्रधानाध्यापिका श्रीमती तृप्ति सिंह महोदया उपस्थिता आसन्। एवं गंगोत्री शिशु मंदिरे संस्कृत दिन उत्सव संस्कृत दिनोत्सवांगतया श्लोक मंत्र गान प्रतियोगिताः समजायन्त। शिवालिका सुतोष प्रथम स्थानम्, अक्षरा प्रेमा सिंहश्च द्वितीय स्थानं, राके रोहि च तृतीय स्थानम्, अमन ऋष्यादश्च समाधानकरं बहुमानं प्राप्नुवन्। वक्तृरूपेण प्रधानाध्यापिका मोनिका घेलडियाल उपस्थाय छात्रान् उद्बोधयत्। एवं संस्कृत बंधूनां सहकारेण लखनऊ महानगरे चतुर्षु स्थलेषु संस्कृत दिनाचरणं प्राचलत्। श्रोतारः अग्रेसरः। श्रीरामस्य आदर्शं पालयेम। मैसूरु रामायणम् अस्माकं भारतस्य नेत्रं। श्रीरामस्य आदर्शः सर्वेषां मार्गदर्शको भवेत्। प्रत्येकमपि जीवने एकवारं वा सम्पूर्णं रामायणस्य पारायणं कुर्यात्। न केवलं भारते, प्रपञ्चे यत्र कुत्रापि रामनाम श्रुतं चेत् देहो रोमाञ्चितो भवति। सर्वत्र कष्टकरं युद्धमयं वातावरणं वर्तते। एतत् सर्वं नश्येत् इति संकल्पः कृतो वर्तते। श्रीराम सीताञ्जनेयाः सर्वेषां मङ्गलं कुर्वन्तु इति श्री श्री दत्त विजयानंद तीर्थ स्वामिनो आशीषा भक्तान् अन्वगृह्णात्। दत्तपीठस्य श्री कार्य सिद्धे आंजनेयस्य सन्निधौ भानुवासरे संपूर्ण श्रीमद् रामायण महायागस्य पूर्णाहुति संदर्भे भागं गृहीत्वा श्रीचरणाः यज्ञपुरुषाय पूर्णाहुतिं समर्पयन्। याग संदर्भे 24,000 आहूतय समर्पिता। 250 श्रीराम जय राम विजय राम, श्रीराम जय राम जपः कृत आसीत्। दत्ताश्रमस्य वेद पाठशालायाः अध्यापकाः छात्राः च समग्रं रामायणं वर्षद्वयं पारायणं कृतवन्तः आसन्। सुरक्षाक्रमाय मार्गसूची नवदेहली कोलकातायां वैद्यायाः उपरि अत्याचार हत्या कारणेन चिकित्सालयेषु उत्तम भद्रता स्वीकार्या इति राष्ट्रीय वैद्यकीय आयोगः वैद्यकीय महाविद्यालयेभ्यः मार्गसूचीं व्यमोचयत्। आवरणेषु अन्तरावरणेषु उत्तम प्रकाश व्यवस्था दिवारात्रो भवेत्। CCTV निर्वहणं, बाह्य रोगिणां विभागः, वैद्यकर्मकराणां वसतिषु छात्रावासेषु भद्रता कर्मकराः नियोक्तव्याः। यथेष्टं सुरक्षाक्रमाः स्वीकार्या इति आदिशत्। चिकित्सालयः दिवारात्रौ उद्घाटिता भवन्ति इति कारणेन तत्र सुरक्षाक्रमाः अपेक्षिताः। औषधालयस्य विविधभागेषु आवरणेषु च अन्धकारः यत्र अस्ति तत्र प्रकाशयुत दीपान् स्थापयेयुः। भद्रता कर्मकराः सर्वत्र भवेयुः। एतेन
अपराधानां स्वयं नियन्त्रणं भविष्यति। एतन्मध्ये चिकित्सालयान् सुरक्षता वलयः इति घोषयन्तु इति भारतीयवैद्यकीयसङ्घः विज्ञापनम् अकरोत्। अग्रिमवार्तां पुनः शृणुमः। बांग्ला हिंसायां 50 जनानां अर्थात 650 जनानां बले बांग्ला हिंसायां ढाका सद्य काले बांग्लादेशे प्रवृत्तायां विद्यार्थी आरक्षण हिंसाचरण प्रतिभटनायां माकिं 50,000 जनाः मृता इति विश्वसंस्थायाः मानवाधिकार कार्यालयस्य प्राथमिक वृत्तम् असूचयत्। वृत्तानुसारं जुलै 16 दिनाङ्कतः आगस्ट 4 दिनाङ्कपर्यन्तं 400 जनाः शेख हसीना प्रधानिन्याः त्यागपत्र प्रदानानन्तरम् आगस्ट 5 दिनाङ्कयोः माकिं 250 जनाः मृताः इति असूचयत्। एतस्मिन् समये एव एकपक्षीयं बन्धनं न्यायाङ्गेतर मरणप्रकरणानि प्रति नूतन सर्वकारः पारदर्शकरीत्या अन्वेषणं कुर्यात् इति वृत्तम् आग्रहम् अकरोत्। तमिलनाडु राज्ये चित्रोद्यमस्य स्थगनं। चेन्नई चरवाणी OTT नामक वेदिकाभ्यः चलचित्ररङ्गं बृहत् आघातं प्राप्नोति इति दक्षिण भारतस्य प्रमुखः तमिलनाडु चित्रोद्यमः तात्कालिकपर्यन्तं चित्रीकरणं स्थगयित्वा नवंबर प्रथम दिनाङ्कात् सम्पूर्णं तमिलु चित्रोद्यमः स्थगनीय इति तमिलु चित्र निर्मापकाः निर्धारं स्वीकुर्वन्। आगस्ट मासस्य 16 दिनाङ्कतः नूतन चलचित्राणां दृश्यकरणं वा निर्माणं वा नास्ति। एतावता आरब्धाः योजनाः आगस्ट 30 दिनाङ्काभ्यन्तरे समापयेयुः। प्रमुख नटानां चलचित्राणां विमोचनानन्तरं 55 दिनानन्तरं OTT मध्ये विमोचयेयुः इति चित्रनिर्मापकसङ्घः निर्धारं स्वीकरोत्। प्रिय श्रोतारः मे बन्धवश्च अग्रिम मुख्यवार्तां पुनः शृणु। राहुलस्य पौरत्वम् आवेदना। नवदेहली लोकसभायाः विपक्षनायकस्य राहुल गान्धेः पौरत्वस्थितिं विचार्य भारतीय जनता पक्षस्य सुब्रह्मण्यन् स्वामी देहली न्यायालयं प्रति आवेदनम् आर्पयत्। 19-2000 वर्षे राहुल ब्रिटिश सर्वकारं समर्पितवृत्ते स्वं ब्रिटिश प्रजा इति अघोषयत्। भारतीयाः द्विपौरत्वं न प्राप्नुयुः इति स्वामिर आरोपं कृतवान्। इति 19-2000 वर्षे एव केन्द्र सर्वकारः राहुलेन स्पष्टताम् ऐच्छत्। एतद् विनापि उत्तरं न प्राप्तम् इति तदा दत्तारोपं प्रत्युत्तरं दृष्ट्वा केन्द्रं निर्देष्टुं न्यायालयं प्रार्थयत्। श्रोतारः अग्रे पुनः वयम् अग्रिम वार्तां शृणुमः। विद्याभ्यास उद्योग योग्यता वा विद्याभ्यासोद्देश्यः विद्याभ्यासस्य उद्देशः कः इति वक्तुं दुष्करं। ज्ञानप्राप्तये विद्याभ्यास इति पुरा कथ्यते स्म। तदा जीवननिर्वहणं सुकरम् आसीत्। इदानीं न तथा। ज्ञानमेव ज्ञानस्य प्रयोजनम् इति प्राचीनानां मतम् आसीत्। तादृशस्य ज्ञानस्य पुरातने काले मान्यता आसीत्। अधुनातनानां दृष्टौ तादृशस्य ज्ञानस्य किमपि मौल्यं नास्ति। कश्चन पाणिनेः सर्वाणि सूत्राणि जानाति, तानि सोदाहरणं व्याख्यातुं शक्नोति, किन्तु तस्य कः अपि उद्योगो नास्ति। तस्य कोऽपि उद्योगो नास्ति। अतः किमपि धनम् आर्जयितुं न समर्थः इति चेत् विद्वांसम् अपि तं समाजे न गणयन्ति, न कापि कन्यां तं वरयते। अन्यो विद्योपि यदि उद्योगी यदि प्रतिमासं रूप्यकाणां 10,000 आर्जयति तस्य समाजे मान्यता भवति। कन्याश्च तं स्वपति कर्तुं सिद्धा भवति। कटु सत्यमिदम्। अतो विद्यया साकम् उद्योगार्हता विद्यार्थीषु उत्पादनीया। संस्कृतम् अधीत्य संस्कृतम् एव अध्यापयितुं शक्नुवन्ति, अन्यत् किमपि कर्तुं ते असमर्थाः इति भावना बभूयते। संस्कृत विद्यार्थिभ्यः उद्योगार्हता देया। तेषु पौरोहित्य कौशलं वा देवतार्चन नैपुण्यं वा ज्योतिष प्रावीण्यं वा उत्पादनीयम्। एवं संगणकयन्त्रेण उपयोगः, संगणकयन्त्रोपयोगः, वसनी
वसन सीवनम इत्यादि तेभ्यो बोधनीय। पाकशास्त्र कौशलं वा यह प्राप्नोति सोऽद्य पर्याप्तं धनं सम्पादयितुं शक्नोति। केवलेन व्याकरण ज्ञानेन तर्क परिष्करण वैचक्षण्येन वा फलं नास्ति। संस्कृत श्लोकान् रचयित्वा ग्राह्यां मनांसि विनोद्य प्राञ्चो धनं यशश्च प्राप्नुवन्ति स्म। अद्य तादृश्या प्रतिभया न किञ्चित् प्रयोजनं कार्यानस्य बस्यानस्य वा चालने कौशलं वरम्। अतः शास्त्रज्ञानेन साकं सप्रयोजनं किञ्चित् कौशलं संस्कृत छात्रैः सम्पादनीयम् इति सत्यं हितं च वचः। प्रिय मित्राणि, समृद्धि वार्ताः समाप्यन्ते। मिलामः पुनः अभिनव वार्ताभिः सह श्वः। तावत् मंगलम भवतु। जयतु संस्कृतम, जयतु भारतम। नमो नमः। साथियों, आप सरल संस्कृत संभाषण इस टेलीग्राम ग्रुप से आप अवश्य जुड़ेंगे, जहां आपको प्रतिदिन संस्कृत समाचार ऑडियो एवं वीडियो देखने को मिलेगा। आज के लिए इतना ही। नमो नमः।